सुखकं सदा विमुक्ति साधकं कलाधरावतं सकं विलासि लोकरक्षकं मुदाकरात्तमोदकं सदा विमुक्ति साधकं कलाधरावतं सकं विलासि लोकरक्षकं अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् नमामि तं विनायकम् नवोदितार्कवास्वरं न मत्सुरारि निर्चरं न तादिकापदुर्धरं न तेतरातिभीकरं नवोदितार्कवास्वरं न मत्सुरारि निर्चरं न तादिकापदुर्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं माहेश्वरं तमाश्रये परात्परं निरन्तरम् निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवत्रमक्षरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् नमस्करोमि भास्वरम् मार्जनं चिरन्तनोक्ति भाजनं पुरारि पूर्वनन्दनं सुरारि गर्वचर्वणम् अकिञ्चनाति मार्जनं चिरन्तनोक्ति भाजनं पुरारि पूर्वनन्दनं सुरारि गर्वचर्वणम् प्रपञ्चनाश भीषणं धनञ्जयादि भूषणं कपोलदानवारुणं भजे पुराण पुराणवारणम् तमेकदन्तमेकमेव चिन्तयामि सन्ततम् विचिन्तयामि सन्ततम् महागणेश पञ्चर गणेश्वरं महागणेश पञ्चरत्न मादरेणयोन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरं आरोगतामदोषताम्
सुपुत्रतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमप्युपैति सोचिरात् अप्युपैति सोचिरात् शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अस्य श्रीगणपति सहस्रनाम महामंत्रस्य गणकऋषिः निजृद्गायत्री छन्दः गां बीजं गीं शक्तिः गूं कीलकं गं गणपतिर्देवता महाविघ्न प्रमुच्यते महादोषात् प्रमुच्यते मम महाफल प्राप्त्यर्थे सर्वकार्य सिद्धिर्भवति पूर्णफल सिद्ध्यर्थे जपपारायण अर्चनं करिष्ये ध्यानम् एकदन्तं चतुर्हस्तं पाशमंकुशधारिणं रदं च वरदं हस्तैर्बिभ्राणामूषकध्वजं रक्तं लंबोदरं शूर्पकर्णं रक्तवाससं रक्तगन्धानुलिप्तांगं रक्तपुष्पैः सुपूजितः भक्तानुकंपिनं देवं जगत्कारणमच्युतं आविर्भूतं च सृष्टादौ प्रकृतेः पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स योगी योगीनां वरः ॐ भद्रं कर्णे ॐ भद्रं कर्णे ॐ भद्रं कर्णे ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः नन्दनोलम्पटो भीमो मेघनादो गणञ्जयः विनायको विरूपाक्षो वीरः शूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादकः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धिसिद्धिविनायकः अविघ्नस्तुम्बुरः सिंहवाहनो मोहिनीप्रियः कटङ्कगो राजपुत्रः शालका सम्मितोमितः कूष्माण्डसामसम्भूतिर्दुर्जयो दुर्जयो जयः भूपतिर्भुवनानाचर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गृणी कविः कवीनां ऋषभो ब्रह्मण्यो ब्रह्मविद्प्रियः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलः पूषदन्तभित् उमाङ्ककेली कुतुकी मुक्तिदः कुलपावनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहत दैत्यश्रीः पादगत्याजितक्षितिः सद्यो जातः स्वर्णमुञ्जमेखली दुर्निमित्तहृत् दुःस्वप्नदुष्टशमनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्रादिवासो विभ्राजिनूपुरः पीताम्बरः खण्डरदः खण्डवैशाखसंस्थितः चित्राङ्गश्यामदशनो फालचन्द्रो चतुर्भुजः योगाधिपस्तारकस्तः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गजपतिर्ध्वजी देवदेवस्मरः प्राणदीपको वायुकीलकः
विशश्चिद्वरदो नादो नादभिन्न महाचलः वराहरदनो मृत्युञ्जयो व्याघ्राचिनाम्बरः इच्छाशक्तिधरो देवत्रातो दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपजः शम्भुहास्यभूः शम्भुतेजः शिवाशोकहारी गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा कुकुप्श्रुतिः ब्रह्माण्डकुम्भश्चिद्व्योम भालः सत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषोऽन्यर्कसोमदृक् गिरीन्द्रैकरदो धर्मो धर्मिष्टः सामबृंहितः गहर्क्षदशनो वाणिजिह्वो वासवनासिकः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामदोदकः कुलाचलांसः सोमाकघण्टो रुद्रशिरोधरः नदीनदभुजः सर्वाङ्गुलीकस्तारकानकः व्योमनाभिश्रीहृदयो मेरुपृष्टोर्णवोधरः कुक्षिस्तयक्षगन्धर्वरक्षः किंनरमानुषः पृथ्वीकटिसृष्टिलिङ्गः शैलोरुदग्रजानुकः पातालजङ्गो मुनिपात्कालाङ्गुष्टस्त्रयीतनुः ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः हृत्पद्मकर्णिकाशाली वियत्केलिसरोवरः सद्भक्तध्याननिगडः पूजावारिनिवारितः प्रतापी काश्यपो मन्त्रा गणकोऽविष्टपी बली यशस्वी धार्मिको जेता प्रमतः प्रमतेश्वरः चिन्तामणिर्द्वीपपतिः कल्पद्रुमवनालयः रत्नमण्टपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोद्धृतपदो ज्वालिनी मौलिलालितः नन्दानन्दितपीठश्रीर्भोर्गदो भूषितासनः सकामदायिनी पीठस्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्यनित्यावतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजाश्रयः लिपिपद्मासनाधरो वह्निधामत्रयाश्रया उन्नतप्रपदो गूढगुल्फसंवृत्तवार्ष्णिकः मीनजङ्गश्लिष्टजानुस्थूलो रुह्प्रोन्नमत्कटिः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्दः कम्बुकण्ठो लम्बोष्टो लम्बनासिकः भग्नवामरदस्तुङ्गः सव्यदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धः सर्पराजोत्तरच्छदः रक्तो रक्ताम्बरधरो रक्तमालाविभूषणः रक्तेक्षणो रक्तकरो रक्ततालोष्टपल्लवः श्वेता श्वेताम्बरधरः श्वेतमाल्याविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरुवीजितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वदेववरशाङ्गी बीजपूरी गदाधरः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः किरीटी कुण्डलीहारी वनमाली शुभाङ्गदः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलशाली मञ्जरी भृत्स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावन्मुद्गरायुधः पूर्णपात्री कम्बुधरो विद्रुताङ्कुशमूलकः करस्ताम्रफलश्चूतकलिकाभृत्कुठारवान् पुष्करस्तस्वर्णघटी पूर्णरत्नाम्बुवर्षकः भारती सुन्दरी नाथो विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रमेश पूर्वाङ्गो दक्षिणो मा महेश्वरः
मही वराह वामांगो रति कंदर्प पश्चिमः आमोद मोद जनन सप्रमोद प्रमोदनः संवर्धित महावृद्धि रुद्धि सिद्धि प्रवर्धनः दंत सौमुख्य सुमुखः कांति कंदलिताश्रयः मदनावत्या श्रीतांग्रिः कृत वैमुख्य दुर्मुखः विघ्न संपल्लवः पद्मः सर्वोन्नत मदद्रवः विघ्न कृन्निम्न चरणो द्राविणी शक्ति सत्कृतः तीव्र प्रसन्न नयनो ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कांतिमंडनः कामिनी कांत वक्त्रश्री अधिष्ठित वसुंधरा वसुधारा मदोन्नादो महाशंख निधि प्रियः नवद्वसुमती माली महापद्मनिधि प्रभुः सर्वसद्गुरु संसेव्यः शोचिष्केश हृदाश्रयः ईशान्यमूर्धा देवेन्द्र शिखः पवननन्दनः प्रत्युग्रनयनो दिव्यो दिव्यास्त्रः शतपर्वदृक् ऐरावतादि सर्वाशा वारणो वारणप्रियः वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जय परिकरो विजया विजयावहः अजयार्चित पादाब्जो नित्यानन्द वनस्थितः विलासिनी कृतोल्लासः शौण्डी सौन्दर्यमण्डितः अनन्तानन्त सुखदः सुमङ्गल सुमङ्गलः ज्ञानाश्रयः क्रियाधार इच्छा शक्ति निषेवितः सुभगा संश्रित पदो ललिता ललिताश्रयः कामिनी पालनः काम कामिनी केलिलालितः सरस्वत्याश्रयो गौरी नन्दन श्रीनिकेतनः गुरुर्गुप्त पदो वाचा सिद्धो वागीश्वरी पतिः नलिनी कामुको वाम रामो ज्येष्ठा मनोरमः रौद्री मुद्रित पादाजो हुम्बीजस्तुंग शक्तिकः विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः अमृताब्धिकृतावासो मदघूर्णितलोचनः उच्छिष्टोच्छिष्टगणको गणेशो गणनायकः सर्वकालिक संसिद्धिर्नित्यसेव्यो दिगम्बरः अनपायोऽनन्त दृष्टिरप्रमेयो जरामरः अनाविलो प्रतिहतिरच्युतो मतमक्षरः अप्रतर्क्यो अनाधारो अनामरो मयोमलः अमेय सिद्धिरद्वैतमघोरोऽग्नि समाननः अनाकारोऽब्धि भूम्यग्नि भलज्ञो व्यक्तलक्षणः आधारपीठमाधार आधाराधेयवर्जितः आकुकेतन आशापूर आकुमहारथः इक्षुसागर मध्यस्थः इक्षुपायस भक्षकः इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः इन्दीवरदलश्याम इन्दुमण्डलमण्डितः इन्दुप्रिय इडाभाग इडावतेन्दिराप्रियः इक्ष्वाकुविघ्न विध्वंसी इति कर्तव्यतो स्थितः ईशानमौलिरीशान ईशानप्रिय ईतिः ईशनात्रय कल्पान्त ईहा मात्र विवर्जितः उपेन्द्र उडु भृन्मौलिरुडुनाथ करप्रियः उन्नतासन उत्तुङ्ग उदारस्ति दशाग्रणीः ऊर्जिस्वानुष्मलप्रदः ऊहापोह दुरासदः ऋग्यजुस्साम नयन रुद्धिः सिद्धिसमर्पकः ऋजुचित्तैक सुलभो ऋणत्रय विमोचनः लुप्तविघ्नस्व भक्तानां लुप्तशक्तिः सुरद्विषाम् लुप्तश्रीर्विमुखार्चानां लूतविस्फोटनाशनः एकारपीठ मध्यस्थ येण पीठकृतासनः येजिताखिल दैत्यश्रीरेधिताखिल संश्रयः ऐश्वर्यनिधिरैश्वर्यमैहिकामुष्मिकप्रदः ऐरं मदसमोन्मेष ऐरावत समाननः ओंकार वाच्य ओंकार ओजस्वानोषधीपतिः औदार्यनिधिरौदत्य धैर्य औन्नत्य निःसमः अङ्कुशस्सुरनागानामङ्कुशाकार संस्थितः असमस्तविसर्गान्तपदेषु परिकीर्तितः कमण्डलुधरः कल्पः कपर्धी कलभाननः कर्म साक्षी कर्म कर्ता कर्मा कर्म फलप्रदः
कदम्बगोलाकाकारः कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कतकः कटिसूत्रभृत् खर्वः खड्गप्रियः कान्तान्तस्थः खनिर्मलः खल्वाटशृङ्गनिलयः कट्वाङ्गी कदिरासदः गुणाढ्योगः नोगस्था गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुडाभिस्तो गुरुगम्यो गुरोर्गुरः घण्टाघर्गरिकामाली घटकुम्भो घटोदरः न्याकारवाच्यो न्याकारो न्याकाराकारशुण्डभृत् चण्डश्चण्डेश्वरश्चण्डी चण्डेशश्चण्डविक्रमः चराचरपते चिन्तामणिश्चर्वणलालसः छन्दश्चन्दोद्भवश्चन्दो दुर्लक्ष्यश्चन्दविग्रहः जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः जप्यो जपपरो चाप्यो जिह्वा सिंहासनप्रभुः स्रवद्गण्डोलसद्दादझङ्कारि भ्रमराकुलः टङ्कारस्पारसंरावष्टङ्कारमणिनूपुरः उद्वयः प्रापत्रयनिवारी च सर्वमन्त्रेषु सिद्धिदः डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः डक्कानिनादमुदितो डौङ्को डुण्डिविनायकः एकारवाच्यो वागीशो विश्वात्मा विश्वभावनः तत्त्वानां प्रकृतिस्तत्त्वं तत्त्वपदनिरूपितः तारकान्तारसंस्थानस्तारकस्तारकान्तकः स्थाणुस्ताणुप्रियः साता स्थावरं जङ्गमं जगत् दक्षयज्ञप्रमथनो दाता दानं दमोदयः दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः दन्तप्रभिन्नाभमालो दैत्यवारणधारणः दंष्ट्रालग्नद्वीपघटो देवार्थनृगजाकृतिः धनं धान्यपतेर्बन्धुः धन्यदो धरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः ध्वनिप्रकृतिचीत्कारो ब्रह्माण्डावलिमेखलः नन्दो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदम् परात्परः पशुपतिः पशुपाशविमोचनः पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः पद्मप्रसन्नवदनः प्रणताज्ञानमोचन प्रमाणप्रत्ययातीतः प्रणतार्तिनिवारणः फणिहस्तः फणिपतिः कूत्कारफणितप्रियः बाणार्चिताङ्घ्रियुगलो बालकेली कुतूहली ब्रह्मब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः बृहत्तरो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तो मनोरमा मेखलाहीश्वरो मन्दमतिर्मत्कमलेक्षणः महाबलो महावीर्यो महाप्राणो महामनाः यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणार्चितः रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्षो लक्षपतिर्लक्ष्यो लयस्थो लड्डुकप्रियः लास्यप्रियो लास्यपरो लाभकृल्लोकविश्रुतः वरण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः वामदेवो विश्वनेता वज्रवज्रनिवारणः विवस्वद्बन्धनो विश्वाधारो विश्वेश्वरो विभुः शब्दब्रह्मशमप्राप्य शम्भुशक्तिर्गणेश्वरः शास्ताशिखाग्रनिलयः शरण्यः शम्भरेश्वरः षड्ऋतुकुसुमस्रग्वी षडाधारः षडक्षरः
संसार वैद्यः सर्वज्ञः सर्वभेषजम् सृष्टिस्थितिलय क्रीडः सुरकुञ्जर भेदकः सिन्धूरित महाकुम्भः सदसद्भक्तिदायकः साक्षी समुद्र मथन स्वयं वेद्यः स्वदक्षिणः स्वतन्त्रः सत्यसंकल्पः सामगानरसः सुखी हंसो हस्तिपिशाचीशो हवनं हव्यकं व्यभुक् हव्यं हुतप्रियो हृष्टो हृल्लेखा मन्त्रमध्यगः क्षेत्रादिपः क्षमाभर्ता क्षमापरपरायणः क्षिप्रक्षेमकरः क्षेमानन्दः क्षोणीसुरद्रुमः धर्मप्रदोर्थदः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः अभिरूप्यकरो वीरश्रीप्रदो विजयप्रदः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः प्रतिवादी मुखस्तम्भो हृष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः लवस्त्रुटिः कलाकाष्ठनिमेषस्तत्परक्षणः घटी मुहूर्तप्रहरो दिवानक्तमहर्निशम् पक्षो मासत्वयन्नाब्धयुगम् कल्पो महालयः राशिस्तारातिथिर्योगो वारः करणमंशकम् लग्नम् होराकालचक्रम् मेरुः सप्तर्षयो ध्रुवः राहुर्मन्दः कविर्जीवो बुधो भौमः शशीरविः कालसृष्टिस्थितिर्विश्वम् स्थावरम् जङ्गमम् जगत् भूरापोग्निर्मरुद्योमाहङ्कृतिः प्रकृतिः पुमान् ब्रह्मा विष्णुः शिवो रुद्र ईशः शक्तिः सदाशिवः त्रिदशः पितरः सिद्धा यक्षा रक्षांसि किन्नराः सिद्धविद्याधरा भूता मनुष्यः पशवः खगाः समुद्राः सरितः शैला भूतम् भव्यम् भवोद्भवः साङ्ख्यम् पातञ्जलम् योगम् पुराणानि श्रुतिस्मृतिः वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वम् काव्यनाटकम् वैखानसम् भागवतम् मानुषम् पाञ्चरात्रकम् शैवम् पाशुपतम् कालामुखम् भैरवशासनम् शाक्तम् वैनायकम् सौरम् जैनमार्हत संहिता सदसद्व्यक्तम् सञ्चेतनमचेतनम् बन्धो मोक्षः सुखम् भोगो योगः सत्यमनुर्महान् स्वस्ति हुम् पट् स्वधा स्वाहा श्रौषट् वौषट् वषट् समः ज्ञानम् विज्ञानमानन्दो बोधः संवित् समः शमः एक एकाक्षराधार एकाक्षरपरायणः एकाग्रधीरेकवीर एकोऽनेकस्वरूपदृक् द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्विपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयातिगः त्रिधा मातृकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तीशस्त्रिलोचनः चतुर्विधवचो वृत्तिः परिवृत्तिः प्रवर्तकः चतुर्मुखमयोपायश्चतुर्वर्णाश्रमाश्रयः चतुर्थी पूजनप्रीतश्चतुर्थीतिथिसम्भवः चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्भुजः पञ्चाक्षरात्मा पञ्चात्मा पञ्चस्य पञ्चकृत्तमः पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चतालः पञ्चकरः पञ्चप्रणवमातृकः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिवात्मकः षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिभेदकः षडङ्गद्वान्तविध्वंसी षडङ्गुलमहाह्रदः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः षट्तर्कदूरः षट्कर्मा षड्गुणः षड्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डलः सप्तस्वर्लोकमुकुटः सप्तसक्तिवरप्रमतः सप्ताङ्गराज्यसुखदः सप्तर्षिगणवन्दितः सप्तच्छन्दोनिधिः सप्तहोत्रः सप्तस्वराश्रयः सप्ताब्धिकेलिकानरः सप्तमातृनिषेवितः
सप्तच्छन्दो मोदमद सप्तच्छन्दो मुख प्रभुः अष्टमूर्तिर्ध्येयमूर्तिर् अष्ट प्रकृति कारणम् अष्टाङ्गयोग फलभृदष्टपत्राम्बुजासनः अष्टशक्तिसमान श्रीरष्टैश्वर्य प्रवर्धनः अष्टपीठोपपीठ श्रीरष्टमातृसमावृतः अष्टभैरव सेव्योष्ट वसुन्द्योष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यः विप्रियः अष्टश्रीरष्टसाम श्रीरष्टैश्वर्य प्रदायकः नवनागासनाध्यासी नवनित्यनुशासितः नवद्वारपुरावृत्तो नवद्वारनिकेतनः नवनाथ महानाथो नवनागविभूषितः नवनारायणस्तुत्यो नवदुर्गानिषेवितः नवरत्नविचित्राङ्गो नवशक्तिशिरोद्धृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः एकादश महारुद्रैस्तुतश्चैकादशाक्षरः द्वादश द्विदशाष्टादिदोर्दण्डास्त्रनिकेतनः त्रयोदशविधा भिन्नो विश्वे देवादिदैवतम् चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभुः चतुर्दशाद्यविद्याडश्चतुर्दश जगत्पतिः साम पञ्चदशः पञ्चदशी शीतांशुनिर्मलः तिथिपञ्चदशाकारस्थित्या पञ्चदशार्चितः षोडशाधारनिलयः षोडशस्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः कला सप्तदशी सप्तदश सप्तदशाक्षरः अष्टादश द्वीपपतिरष्टादश पुराणकृत् अष्टादशौषधी सृष्टिरष्टादशविधि स्मृतः अष्टादश लिपिव्यष्टि समष्टिज्ञानकोविदः अष्टादशान्न सम्पत्तिरष्टादश विजातिकृत् एकविंशः पुमानेकविंशत्यङ्गुलिपल्लवः चतुर्विंशति तत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशति तारेशः सप्तविंशति योगकृत् द्वात्रिंशद्भैरवादीशश्चतुस्त्रिंशन्महाप्रदः षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलात्मकः पञ्चाशद्विष्णुशक्तीशः पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुश्रेणिस्त्रिषष्ट्यक्षरसंश्रयः पञ्चादशाक्षरश्रेणिः पञ्चाशद्रुद्रविग्रहः चतुष्षष्टिमहासिद्धियोगिनी वृन्दवन्दितः नमदेकोन पञ्चाशन्मरुद्वर्गनिरर्गलः चतुष्षष्ट्यर्थनिर्णेता चतुष्षष्टिकलानिधिः अष्टषष्टिमहातीर्थक्षेत्रभैरववन्दितः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दः शतहृदिः शतपत्रायते क्षणः शतानीकः शतमुखः शतधारवरायुधः सहस्रपत्रनिलयः सहस्रपणिभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः दशसाहस्रफणिभृत्फणिराजकृतासनः अष्टाशीतिसहस्राद्यमहर्षिस्तोत्रपाठितः लक्षाधारः प्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः चतुराशीतिलक्षाणाम् जीवानाम् देहसंस्थितः कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः शिवोद्भवाद्यष्टकोटिवैनायकदुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणीप्रणतपादुकः अनन्तदेवता सेव्यो ह्यनन्तशुभदायकः अनन्तनामानन्तश्रीरनन्तोऽनन्तसौख्यदः अनन्तशक्तिसहितो ह्यनन्तमुनिसंस्तुतः अनन्तमुनिसंस्तुत ॐ नम इति ॐ भद्रं कर्णे ॐ भद्रं कर्णे ॐ भद्रं कर्णे Thank you.
समर्चना समर्पित प्रमोदकै प्रमोदकै प्रमोद मोद मोदकम् यदर्पितम् समर्पितम् न वान्यधान्य निर्मितम् न खण्डितम् न खण्डितम् न खण्डमण्डनम् कृतम् जातिकृत् स्वनिष्ठ भेदवर्जितम् निरञ्जनम् च निर्गुणम् निराकृतिम् च निष्क्रियम् सदात्मकम् चिरात्मकम् सुखात्मकम् परम् पदम् भजामि तम् गजाननम् स्वमाययात विग्रहम् शङ्करं धनञ्जय प्रभञ्जनम् त्वमेव दीक्षितः क्षितिर्निसाकरः प्रभाकरः पराचर प्रचार हेतुरन्तराय शान्तिकृत् कलापमन्दिरम् महान्तराय दुस्तम श्यामर्कमाश्रितोदरम् शब्दितो विनायकः शशाङ्कशेखराकृतः प्रनृत्यति नमामि नाकनायकैकनायकम् विनायकम् कलाकलापकल्पनानि दानमादिपूरुषम् गणेश्वरम् गुणेश्वरम् महेश्वरात्मसम्भवम् स्वपादमूलसेवि नाम पारवैभवप्रदम् भूषणम् सनन्दनादिवन्दितम् समस्त सिद्धिसेवितम् सुरासुरौघयोस्तदा जयप्रदम् भयप्रदम् समस्त विघ्नघातिनम् स्वभक्तपक्षपातिनम् काराम्बुजातकङ्कण पदाब्ज किङ्किणीगण गणेश्वरो ङ्गभूषणम् जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवादनेक दुर्गृहाच्चिदेक विग्रहः यो भक्तिः प्रवणः परावरगुरोस्तोत्रम् गणेशाष्टकम् शुद्ध संयतचेतसा यदि पठेन्नित्यम् त्रिसन्ध्यम् पुमान् तस्य श्रीरतुलास्य सिद्धिसहिता श्रीशारदा सारदा स्याताम् तत्परिचारिके किल तदा काः कामनानाम् कथाः Yeah.
वाहन मोदक हस्ता चामर कर्ण विलंबित सूत्र वामन रूप महेश्वर पुत्र विघ्न विनाशक पाद नमस्ते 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 नमः। सुरासुरैर्नमस्कृतं ज्वरादिमृत्युनाशकं गिरा गुरुं श्रिया हरिं जयन्ति यत्पदार्चकं नमामि तं गणाधिपं कृपा नमः पयोनिधिम् कृपा नमः पयोनिधिम् गिरीन्द्रचामुखाम्बुज प्रमोददान भास्करं करीन्द्रवक्त्रमानतागसङ्गवारणोद्यतं सरीसृपेशबद्ध कुक्षिमाशयामि सन्ततं शरीरकान्ति निर्जिता च बन्धुबाल सन्ततिम् बन्धुबाल सन्ततिम् शुकादिमौनि वन्दितं गकारवाद्यमक्षरं प्रकाममिष्टदायिनं सकामनं रपङ्क्तये चकासनं चतुर्भजैर्विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम् नमाम्यहं गणाधिपम् त्वदायकं स्वरादिलोकदायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजैर्धरन् विकारशून्यमानसैर्वृदा सदा विभावितं मुदा नमामि विघ्ननाशकम् नमामि विघ्ननाशकम् क्षमापनोदनक्षमं समाहितान्तरात्मनं समाधिभिः सदार्चितं क्षमानिधिं गणाधिपं रमादवादिपूजितं यमान्तकात्मसम्भवं क्षमादिषड्गुणप्रदं नमामि तं विभूतये नमामि तं विभूतये। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय पराय परमात्मने लंबोधरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नप्यूह विनाशनम् ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रहः
हेरंबाय नमो नमः। सर्वसिद्धि प्रदोसि त्वं सिद्धि बुद्धि प्रदो भव। अतो महात्मनम् अचिन्त्यमेवं गजाननं भक्तियुतं भजामः। सुसिद्धिदं भक्तिजनस्य देव सकामिकानामिह सौख्यदन्तम्। अकामिकागां भवबन्धहारं गजाननं भक्तियुतं भजामः। सुरेन्द्रनेन्यं ह्यसुरैः सुसेव्यं समानभावेन विराजयन्तम्। अनन्तबाहुं मुषकत्वजं तं गजाननं भक्तियुतं भजामः। सदा सुखानन्दमयं जले च समुद्रजे इक्षुरसे निवासम्। द्वन्द्वस्थयानेन च नाणरूपं गजाननं भक्तियुतं भजामः। चतुःपदार्था विविधः प्रकाशास्त एव हस्तः स चतुर्भुजं तम्। अनाथनाथं च महोदरं वै गजाननं भक्तियुतं भजामः। अजं निर्विकल्पं निराकारमेकं निरानन्दमानन्दमद्वैतपूर्णम्। परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम गणेशं भजेम। सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम गणेशं भजेम। जगत्कारणं रूपं सुरादिं सुखादिं गुणेशं गणेशम् जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजेम गणेशं भजेम। भक्तानां वरदायकं भयहरं भक्तिप्रियं भाग्यदं संसारस्य महातरुं मतिवरं मन्दस्मितं सुन्दरं विघ्नं विघ्नहरं विशालहृदयं विश्वप्रियं व्यापकम्। इडगुंजी पुरवास भक्त सदनं वंदे गणानां प्रभुं श्यामं मनोहरं शांतं द्विभुजं करुणानिधिं कला सिद्धिप्रदं सत्यं
भक्ताशा परिपूरकम् चतुर्थी व्रत संतुष्टम् चतुर्वर्ग फलप्रदम् चिंता विनाशकम् वंदे चिंतामणि समं गुरुं पंचखाद्य प्रियं नित्यं सर्वविघ्न विदूरकम् गकार जप संतुष्टं गंध सिंधूरलेपकं देवानां प्रथमं वंद्यं तापत्रय निवारकं महागणपतिं वंदे इडगुंजीपुराश्रितं नित्यं यः पठति स्तोत्रं गजवक्त्रं स्मरन् हृदि असाध्यं साधयेन्मत्यः सर्वत्र विजयी भवेत् विद्यार्थी लभते विद्यां पुत्रार्थी पुत्रमाप्नुयात् आरोग्यं लभते रोगी दरिद्रो लभते धनम् गणनाथाय सिद्धि बुद्धि युताय च सर्वप्रदाय देवाय पुत्र वृद्धि प्रदाय च गुरुदराय गुरवे गोत्रे गुह्यासिताय ते गोप्याय गोपिता शेष भुवनाय चिदात्मने गोप्याय गोपिता शेष भुवनाय चिदात्मने विश्वमूलाय भव्याय विश्वसृष्टिकराय ते नमो नमस्ते सत्याय सत्यपूर्णाय शुंडिने एकदंताय शुद्धाय सुमुखाय नमो नमः प्रसन्न जनपादाय प्रणतार्ति विनाशिने प्रसन्न जनपादाय प्रणतार्ति विनाशिने देवेश संततिं सुदृढां कुरु भविष्यन्ति ये पुत्रा मत्कुले गणनायकः ते सर्वे तव पूजार्थं निरता स्युर्वरो मतिः पुत्र प्रदमिदं स्तोत्रं सर्वसिद्धिप्रदायकम् पुत्र प्रदमिदं स्तोत्रं सर्वसिद्धिप्रदायकम् पुत्र प्रदमिदं स्तोत्रं सर्वसिद्धिप्रदायकम् शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुः कामार्थ सिद्धये प्रथमं वक्रतुण्डं च
एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रम् षट्भिर्मासैः फलम् लभे संवत्सरेण सिद्धिम् च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः श्रीगणेशपुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। सृष्टादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्र ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वे शम्भुना सम्यगार्चितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्ते विष्णुनार्चितं सदैव पार्वती पुत्र ऋणनाशं करोतु मे। महिषस्य वधे देव्याः गणनाथ प्रपूजित सदैव पार्वती पुत्र ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वे कुमारेण प्रपूजित सदैव पार्वती पुत्र ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वती पुत्र ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थे पूजितो गणनायकः सदैव पार्वती पुत्र ऋणनाशं करोतु मे। पालनाय च तपसा विश्वामित्रेण पूजिता
पार्वती पुत्र ऋणनाशं करोतु मे। गजाननाय गांगेय सहजाय सदात्मने गौरी प्रियतनुजाय गणेशायास्तु मंगलम्। नागयज्ञोपवीताय नत विघ्न विनाशिने नंद्यादि गणनाथाय नायकायास्तु मंगलम्। इभवक्त्राय चेन्द्राय वंदिता चिदात्मने ईशान प्रेम पात्राय ज्येष्ठदायास्तु मंगलम्। सुमुखाय सुषुंडाग्रो क्षिप्तामृत घटाय च सुरवृंद निषेव्याय सुखदायास्तु मंगलम्। चतुर्भुजाय चंद्रार्थ विलसन्मस्तकाय च चरणावसतानस्ततारणायास्तु मंगलम्। वक्रतुंडाय वटवे वन्याय वरदाय च विरूपाक्ष सुतायास्तु विघ्ननाशाय मंगलम्। प्रमोदामोद रूपाय सिद्धि विज्ञान रूपिणे प्रकृष्ट पापनाशाय फलदाय मंगलम्। गणनाथाय मंगलम् हरसूनुवे मंगलम्। विघ्नराजाय विघ्नहर्त्रेस्तु मंगलम्। श्लोकाष्टकमिदं पुण्यं मंगलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये।